दुर्गे भगवति समये देवी दुर्गायै नमः। एषं सिन्दूरकं समर्पयामि। सिन्दूरमुद्रां प्रदर्शयेत्, जलभारं दद्यात्, मुखवस्त्रं दर्शयेत्, गन्धेन गर्भस्य विधाय वामहस्तखण्डं धारयेत्। सिन्दूरार्पणेन भगवान् प्रियन्दानु मम हस्ते अलदागपात्रं भूय। ॐ अवतारमिमं देवगृहाणा वरमेश्वर मया निवेदितं भगडा भगडकल्याण भैरवी देदीप्यमानो नयनाभिराम कस्तूरिकागन्धमयेन जुगुदा विभिन्न पुष्पैरनुदाप्यमान शोभार्चनसे गुरुमावगिरिण। ॐ अलक्तं ब्रह्माणस्पष्टं दिव्यरूपं मनोहर स्त्रीसाङ्गृपङ्करं शैव अलक्ताङ्गृह्यता अपतिष्ठपुरुषकं गृहसि भयमेषं भगवति समय देवी दुर्गायै एषं अलत्रकां समर्पयामि। अलतकं मुद्रां प्रदर्शयेत्, जलधारं दद्यात्, मुखवस्त्रं दर्शयेत्, गन्धेन गर्भसुविधाय वामहस्तखण्डं गन्धं धारयेत्। अलक्तार्पणेन भगवान् श्रीसिद्धदेवी दुर्गायै प्रियं दानो मम। ॐ श्री परमात्मने नमो नमः। तथा देवी दुर्गास्य अङ्गपूजायां गुर्जरे ॐ वरायै नमः पाद्यं पूजयामि। ॐ चामुण्डाय नमः जाङ्घ्ये पूजयामि। महेन्द्रे नमः जानुनि पूजयामि। ॐ बागेश्वर्यै नमः उरुं पूजयामि। ॐ ब्रह्मे नमः गुह्यं पूजयामि। ॐ कल्लरत्ने नमः कटिं पूजयामि। ॐ जगन्मयाय नमः नाभिं पूजयामि। महेश्वर्यै नमः गुहिं पूजयामि। ॐ सरस्वती नमः हृदयं पूजयामि। कतोन्ने नमः कण्ठं पूजयामि। शिवदत्ते नमः हस्तं पूजयामि। नारसिंहे नमः बाहुं पूजयामि। इन्द्राण्ये नमः मुखं पूजयामि। शिवाय नमः नासिकं।